पूर्णाय नमः ॐ शिवाय नमः ॐ देवजै नमः ॐ भीमाय नमः ॐ पु्यै नमः ॐ सरस्वत्यै नमः ॐ सर्वज्ञायै नमः ॐ नमः ॐ र्वाण्यै नमः ॐ शिववल्लभायै नमः ॐ वेदवेद्याय नमः ॐ महाविद्यायै नमः ॐ विद्यादात्यय नमः ॐ विशारदायै नमः ॐ कुमार्यय नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्यै नमः ॐ भयहारिण्यै नमः ॐ भवान् जय नमः ॐ विष्णुजनञ्जय नमः ॐ ब्रह्मादिजनञ्जयी नमः ॐ गणेशजनञ्जयी नमः ॐ शिक् नमः ॐ कुमारजन नमः ॐ शुभाजय नमः ॐ भोगप्रदायै नमः ॐ भगवज्जै नमः ॐ भक्ताभीष्टप्रदायिन् नमः ॐ भवलोकहराय नमः ॐ भव्यायै नमः ॐ शुभ्राय नमः ॐ परममङ्गलायै नमः ॐ भवान् नमः ॐ चञ्चलाय नमः ॐ गौर्यय नमः ॐ चारुचन्द्रकलाधरायै नमः ॐ विशालाक्षे नमः ॐ विश्वमतायै नमः ॐ विश्ववन्द्यायै नमः ॐ विलासिञ्जये नमः ॐ आर्यायै नमः ॐ कल्याणनिलयायै नमः ॐ रुद्राय नमः ॐ कमलासनायै नमः ॐ शुभप्रदायै नमः ॐ शुभायै नमः ॐ अनन्तायै नमः ॐ मत्तपेनपयोधराय नमः ॐ अम्बाजय नमः ॐ संहारमथञ्जय नमः ॐ मृडाञ्जय नमः मङ्गलाय नमः ॐ विष्णुसङ्गेलिताय नमः ॐ सिद्धाय नमः ॐ ब्रह्माण् ये नमः ॐ सुरसेविताय नमः ॐ परमानन्ददाय नमः ॐ शान्त्य नमः ॐ परमानन्दरूपिण्यय नमः परमानन्दजनञ्जय नमः ॐ परमानन्दप्रदाय नमः ॐ परोपकारनिरताय नमः ॐ परमाय नमः ॐ भक्तवत्सलाय नमः ॐ पूर्णचन्द्र